सूरदासः अष्टसप्तत्यधिकचतुर्दशशततमे वर्षे उत्तरप्रदेशस्य एकस्मिन् ग्रामे जातः सूरदासः भगवतः कृष्णस्य अनन्यः भक्तः भक्तिकालस्य महान् कविः च आसीत्। स जन्मान्धः आसीत्, किन्तु सः भगवतः कृष्णस्य सजीवचित्रणम् एवं प्रकारेण कृतवान् यत् केचन जनाः विश्वासं न कुर्वन्ति यत् सः जन्मान्धः आसीत्। सः कृष्णस्य बाल्यकालस्य स्वरूपं तस्य काव्येषु सुन्दररूपेण कृतवान्। एतदर्थम् एव जनाः तं वात्सल्यरसस्य सम्राट् इति नाम्ना अपि सम्बोधयन्ति। तस्य प्रमुखाः रचनाः सुरसागरः, सुरसारावली, साहित्यलहरी आसन्। सूरदासस्य काव्येषु प्रकृतिसौन्दर्यस्य चित्रणम् अपि प्राप्यते। सः मातुः यशोदायाः शीलं, गुणः इत्यनयोः सुन्दरं चित्रणं कृतवान्। सूरदासस्य जन्मस्थानं, जन्मदिनाङ्कः च इत्यनयोः विषये अधुना अपि मतभेदः अस्ति, किन्तु तस्य काव्यानि अधुना अपि लोकप्रियाणि सन्ति। तस्य जीवनस्य उपरि बहूनि चलचित्राणि निर्मितानि। यत्र अपि कृष्णस्य सत्सङ्गः भवति तत्र जनाः सूरदासम् अपि स्मरन्ति।